ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। अहम् इदानीं प्रथमतया ऋग्वेदविषये काञ्चित् कक्ष्यां चालयन् अस्मि। एतैः साई सुसर्ला महोदयैः अहं प्रार्थितः। यद्यपि अहं कृष्णयजुर्वेदे बहु मया परिश्रान्तं, तथापि ऋग्वेदविषये अस्मिन् कार्यक्रमे पाठनीयमिति यदा तैः प्रार्थितः, तदर्थमपि काञ्चित् सामग्रीं मया तत्र योजयित्वा अत्र भवतां पुरस्तात् उपस्थाप्यते। भवतु नाम यदा यदा भवतां मध्ये किञ्चित् प्रष्टव्यमस्ति पृच्छन्तु, यद्वा अन्ततः अपि मेल् रूपेण वा फोन् रूपेण वापि सम्पर्कः साधयितुं शक्यते। भवतु नाम अत्र उभयोरपि यः पाठयति यः पठति उभयोरपि तत्र एकः सम्यक् समावेशः यदि भवति तर्हि अग्रेपि यदा एषा कक्षा समाप्यते तदनन्तरमपि सम्पर्कस्तु साधयितुं शक्यते, एतत् अग्रे अनुवर्तयितुमपि शक्यते। अतः एव एक वेदाभिमानी कुटुम्बत्वेन वेदे श्रद्धावताम् एका गोष्ठी भवतु इति आशास्य प्रारभामि। अत्र ए कोर्स अबाउट ऋग्वेद इत्यस्ति, अतः अत्र ऋग्वेदस्य पाठनं न भविष्यति, ऋग्वेदविषयकः एव एषः कार्यक्रमः अस्ति। तत्र पूर्वमेवं उपोद्घातरूपेण किञ्चित् पश्यामः। वेदो नाम किं, कुतः तदपेक्षितम् अस्माकं, तद्विषये कथं वयं ज्ञातुं शक्नुमः इत्यादि प्रायेण सर्वेषां मनसि एते प्रश्नाः उदेश्यन्ते एव। अतः पूर्वं वेदशब्दः, वेद इत्युक्ते कथं सः निष्पन्नः, कस्मिन् कस्मिन् अर्थे प्रयुज्यते, तदनन्तरं किम् इति प्रश्नस्य अर्थः एवमस्ति, उद्देश्यम् एवमस्ति, वेदस्वरूपं किं, वेदस्य लक्षणं किम् इत्यादि किम् इत्यस्य अर्थः प्रायेण आङ्ग्लभाषायाम् एवम् उच्यते, वाट्, वै, हौ इति। एतत् तृतीयं मया तत् योजितमस्ति। ऋग्वेदस्य विषये अनन्तरम् आगच्छामः। प्रथमं वेदसामान्यस्य, वेद इत्युक्ते किम् इति विषये पूर्वं ज्ञातव्यमस्ति, अनन्तरं वेदेषु ऋग्वेदोऽपि अन्तर्भवति, तद्विषये किञ्चित् विशिष्टरूपेण अस्माभिः अग्रे अध्ययनं करिष्यते। वेदशब्दसामान्यस्य संस्कृतभाषायां प्रायेण सर्वेषां शब्दानाम् एकः प्रकृत्यंशः भवति। प्रकृतिः इत्युक्ते धातुर्वा भवति यद्वा प्रातिपदिकम् इति वदामः। नामपदेषु प्रातिपदिकं भवति, क्रियापदेषु धातुः अस्य पूर्वभागस्य पूर्वांशस्य प्रकृतिः इति नाम भवति। द्वितीयंशः विकृतिः इति भवति। प्रकृति विकृति संयुक्तं सर्वं पदं संस्कृतभाषायाम्। उत्तरभागस्य विकृत्यंशस्य प्रत्ययः इति सामान्येन नाम भवति। प्रकृतिप्रत्ययात्मकं सर्वं पदं। तत्र वेदशब्दे का प्रकृतिः का विकृतिः एवं ज्ञातव्यं भवति। अतः क्रियापदानां कृते धातवः प्रकृतयः भवन्ति। धातूनाम् एका पट्टिका भगवता पाणिनिना महर्षिणा विरचिताः सन्ति। सा पट्टिका धातुपाठरूपेण प्रसिद्ध्यति। तत्र चत्वारः धातवः वेदशब्दस्य निष्पादने उपयुज्यन्ते। एकमस्ति विदज्ञाने, एतत् द्वितीयगणे अदादिगणे भवति। वेत्ति इति रूपं भवति अस्य, जानाति अवगच्छति इत्यर्थः। वेदशब्दः ज्ञानकरणं भवति। विदन्ति अनेन इति वेदः। द्वितीयः धातुः विदसत्तायाम् इति एकः धातुरस्ति, एषः दिवादिगणे अस्ति। विद्यते इति रूपं तत्र अस्ति इत्येव अर्थः, सत्तैव अर्थः।
विदसत्तायाम् इत्युक्ते यद्यद् सर्वदा अस्ति तत्सर्वम् अस्मिन् अस्ति। वेदस्य आनन्त्यम् अस्मात् ज्ञाप्यते। तृतीयः धातुः अस्ति विदुल् लाभे इति। लाभो हि नाम कस्यचित् अभीष्टस्य विषयस्य कामितस्य विषयस्य लाभः प्राप्तिः। वेदात् सर्वं प्रसिद्ध्यति इति एकं वचनं विद्यते। यद्यदभीष्टमस्माकम् ऐहिकं वा आमुष्मिकं वा निःश्रेयसं सर्वम् अस्मात् करणात् वेदोक्त उपाय अनुष्ठानात् लब्धुं शक्यते इत्यर्थे विदुल लाभे इत्यस्मादपि वेदः इति शब्दः संजायते। चतुर्थः धातुरस्ति विद विचारणे। एषः रुधादिगणे अस्ति। विन्ते इति प्रथमपुरुष एकवचने रूपमस्य। विचार्यते कश्चित् विचारं करोति। वेदशब्दः विचारार्थकोऽपि भवति। अतः ज्ञान सत्ता लाभ विचारणादि अर्थचतुष्टयं मिलित्वा अस्य शब्दस्य अर्थम् अस्मान् अवगमयन्ति। एभ्यः चतुर्भ्यः धातुभ्यः विभिन्नप्रकारेण तेषां तिङ्प्रत्यय योजनेन वेत्ति इति वा विद्यते इति वा विदन्ति विन्ते विन्ते विन्दाते विन्दते इति विन्दते इति विचारणे अपि भवति। विन्दति इति लाभे भवति। तत्र चतुर्भ्यः धातुभ्यः विभिन्न अर्थकेभ्यः एकः शब्दः निष्पन्नः इत्युक्ते वेदशब्दः। अतः वेदः ज्ञानमयः। वेदादस्माकं सत्तापि ज्ञायते। अहं कः कीदृशः कथं स्यां किं किं मया करणीयं किं न करणीयम् इत्यादि विषये ज्ञानं भवति इति कृत्वा सत्तायाः अपि अस्माकं यथा वयं भवामश्चेत् अस्माकं भावस्य साफल्यं भवति। तादृशसत्ता सत्ताशब्देन अत्र उच्यते। स्वरूप अनुगुण अवस्थितिः। एवं सर्वविषय लाभार्थं धर्मार्थ काममोक्षाणां लाभार्थमपि वेदात् अस्माकम् उपायाः लभ्यन्ते ज्ञायन्ते। तत्र सर्वं यद्यदुच्यते तत् विचारपूर्वकमेव उच्यते। बहुत्र प्रश्नोत्तररूपेण भवति, आचार्यशिष्यसंवादरूपेण भवति, बहु आख्यायिकाभ्यः एवं ऐतिहासिक विषयद्वारा एते एवम् अकुर्वन् प्राप्तवन्तः भवन्तोपि एवं कृत्वा तदेव प्राप्तुं शक्नुवन्ति इत्यादि दृष्टान्तादिकम् एवं रूपेण सर्वत्र विचारपूर्वकमेव किञ्चित् विधीयते निषिध्यते वा एवं कुरु एवं मा कुरु इत्यादि रूपेण विचार्य किञ्चित् उच्यते। अतः वेदाद्य ज्ञानम् अस्माभिः लभ्यते। तदस्माकं स्वरूपस्य ज्ञानार्थं स्वरूप अनुगुण क्रियानुष्ठानार्थं तदनुसारम् अभीष्टफल लाभार्थं एतदपि विचार्य कर्तुम् अस्मान् शक्तान् करोति। अतः वेदशब्दः प्रायः अस्माकं संस्कृतेः मूलमस्ति। यः कोऽपि आस्तिकः इत्युक्ते वेदे श्रद्धावान् आस्तिकः इति सामान्येन वक्तुं शक्यते। अत्र वेदे कश्चन विशेषोऽपि विद्यते सामान्यसंस्कृतापेक्षया। सः स्वरयुक्तत्वम् इत्येकः प्रसिद्धः अंशः। वेदे यद्यदुच्यते तत्सर्वम् उदात्त अनुदात्त स्वरित रूप विभिन्न स्वरैः युक्तत्वं प्रत्येकस्य वेदाक्षरस्य प्रत्येकस्य अक्षरस्यापि उदात्तानुदात्त स्वरतयोः अन्यतरः स्वरः अवश्यं भवति। अतः अहं तत्र लिखितवान् वेदः आद्युदात्तः इति। वेदशब्दस्य द्वेधा स्वरः शक्यते। वे इति वा उदात्त स्यात्, दः इति वा उदात्त स्यात्। वे इति अक्षरस्य प्रथमाक्षरस्य उदात्तत्वम् अस्ति चेत्
तस्य आद्युदात्तः इति वदामः। आद्यक्षरम् उदात्तम् इत्यर्थः। यदि दकारः उदात्तो भवति तर्हि तस्य अन्तोदात्तः इति वदामः। अपि तु यदस्माभिः अद्य पठ्यते वेदग्रन्थस्य वेदाख्यशब्दराशेः विषये सः आद्युदात्तेन वेदशब्देन बोध्यते, न तु अन्तोदात्तेन। तयोः अर्थभेदोऽपि भवति, प्रक्रियाभेदोऽपि भवति। तत्र उच्चारणे एव एषः भेदः ज्ञातुं शक्यते, न लेखनेन। अतः वेदः इति आद्युदात्ते प्रयोगः भवति, वेदः इति अन्तोदात्ते प्रयोगः भवति। अत्र वेदः इत्येव वक्तव्यम् इत्यर्थं मया वेदः आद्युदात्तः इति लिखितमस्ति। तस्मादेव कारणात् येभ्यः विभिन्नेभ्यः धातुभ्यः यदा प्रत्यययोजनं क्रियते मिलित्वा तस्य शब्दस्य यथा आद्युदात्तत्वं स्यात् तथा तस्य निष्पत्तिः प्रक्रिया च ज्ञातव्या भवति। अनन्तरं वेदाः कति भवन्ति, येषां नामादिकं किम् इत्यपि वेदाः चत्वारः इति प्रसिद्ध्यते। ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः इति। अतः वेदेषु विभिन्न अंशबोधनार्थं विभिन्नप्रकारेण शब्दराशयः भवन्ति। तेषु मन्त्राः इति केचन भागाः भवन्ति, ब्राह्मणम् इति कश्चन भागः भवति। मन्त्रब्राह्मणयोर्वेदनामधेयम् इति सूत्रकारेरुक्तमस्ति। श्रुतावपि ऋतः सामान् यजुगुंषी साहिश्रीरमृता सताम् इत्युच्यते। एतत्तु सतां नाम सज्जनानां, सज्जनाः नाम आस्तिकाः, धर्मे श्रद्धावन्तः, धर्म अनुष्ठातारः इत्यर्थः। तादृशां सतां एषः वेदः अमृता श्रीः भवति। अमृता नाम शाश्वता इत्यर्थः। श्रीः नाम ऐश्वर्यं, लक्ष्मीः। सताम् अमृता श्रीः ऋचः सामानि यजुगुंषि इति श्रुतिरेव वक्ति। ऋग्वेदे ऋक् नाम प्रधानभूतः अंशः, आधारभूतः अंशः। प्रत्येकस्य मन्त्रस्य ऋक् इति केषाञ्चन नाम, केषाञ्चन मन्त्राणां यजुः इति नाम, अन्येषां केषाञ्चन साम इति नाम भवति। एवं त्रिप्रकारकमन्त्राः चतुर्ष्वपि वेदेषु भवन्ति। वेदाः चत्वारः। वेदोक्त वेदे विद्यमान मन्त्राणां प्रकाराः त्रीण्येव, ऋग्वा यजुर्वा सामवा इति। येषां मेलनेन विभिन्नवेदेषु यस्य यस्य आधिक्यं भवति, ऋचाम् आधिक्येन वर्तमानस्य वेदभागस्य ऋग्वेदः इति नाम, यजुषां प्राचुर्यं यत्र भवति तत्र यजुर्वेदः इति समाख्या भवति। ऋचामेव प्रायेण गानरूपेण यत्र उच्यते तस्य साम इति वदामः। साम्नाम् आधिक्यं यस्मिन् वेदे सः सामवेदः इति। अथर्ववेदेपि ऋचाम् आधिक्यमेव विद्यते, विनियोगभेदेन तत्र यद्यत् कार्यं विधीयते तत् शान्तिकर्मसु पौष्टिककर्मसु इति द्वेधा तत्र विभागः कृतः। कस्यचित् कश्चन समस्यादिकम् अस्ति, क्लेशः विद्यते चेत् तस्य परिहारः कथम् इति विविच्य यद् उच्यते तत् शान्तिकर्म इत्यस्ति। आपन्नस्य क्लेशस्य निवर्तनं। द्वितीयं पौष्टिकम् इति। यथा कस्यचित् आरोग्यम् इष्यते, व्याधिग्रस्तः आरोग्यम् इच्छति, तर्हि व्याधिशान्तिः शान्तिकर्मणा भवति। कस्यचित् मेधायाः वर्धनम् इष्यते, अतिमेधावी स्याम् इति कश्चित् इच्छति चेत् तस्य पौष्टिकम् इत्युच्यते। तत्र न किमपि निवर्त्यते, अपि तु अतिशयः साध्यते। इदानीं यदस्ति ततोपि अधिकतया किञ्चित् लब्धव्यं चेत् तस्य पौष्टिकं पुष्टिकरणम्। अथर्ववेदे शान्तिपौष्टिककर्माणि। अन्यच्च केषाञ्चन विषये यदि अस्माकं विरोधादिकम् अस्ति तर्हि मारणादिकमपि तत्र उक्तमस्ति, अभिचारः इत्युच्यते।
येषां चतुर्णामपि वेदानां मध्ये अथर्ववेदस्य पृथक्तया किञ्चित् उच्यते विनियोगविशेषेण। अवशिष्टानां त्रयाणां यज्ञे साक्षात् विनियोगः। अतः यज्ञं व्याख्यास्यामः सः त्रिभिः वेदैः क्रियते इति सूत्रकारः वदन्ति। यज्ञेषु सर्वदा उपयोगः ऋचां यजुषां साम्नां च भवति। यज्ञेष्वपि यत्र कुत्रापि लोपः सञ्जायते, कश्चन क्लेशः भवति, तर्हि तस्य शान्त्यर्थमपि आथर्वणिकप्रयोगाः तत्र विहिताः। यज्ञं विहायापि लौकिकादि प्रयोजनार्थं प्रयोगः अथर्ववेदात् भवति। वेदाः चत्वार एव, तत्र सन्देहो मास्तु। किन्तु सर्वेषु चतुर्ष्वपि वेदेषु त्रिप्रकारकाः एव मन्त्राः भवन्ति। तेषां ऋक्त्वं वा यजुष्त्वं वा सामत्वं वा अस्ति। अनन्ता वै वेदाः इत्युक्तमस्ति। तद्विषये एका आख्यायिका अपि प्रसिद्ध्यते। भरद्वाजो नाम कश्चित् ऋषिः ब्रह्मचर्यं वेदाध्ययनं प्रारब्धवान्। तस्य एकशाखा अध्ययनेन तृप्तिः नासीत्। समग्रं वेदम् अधीत्यैव अनन्तरं ब्रह्मचर्यं समाप्य अग्रेतनं गृहस्थाश्रमादिकं स्वीकर्तुं सः इच्छति। तर्हि तस्य शत आयुष्यपि, शतवर्ष आयुष्यपि वेदाध्ययनं न सम्पूर्णं। तर्हि सः इन्द्रं प्रति प्रार्थनां कृत्वा पुनरेकम् आयुषं लब्धवान्। पुनः द्वितीये शतसंवत्सरेपि वेदाध्ययनमेव अनुवर्तितवान्। तस्यान्तेपि वेदाध्ययनं समाप्तं वेदस्य अनन्तत्वात्। तर्हि पुनः तृतीयमपि आयुः स्वीकृत्य 103 वर्षाण्यपि अध्ययनमेव कुर्वन् आसीत्। तदापि वेदाध्ययनं न समाप्तं। तर्हि चतुर्थम् आयुः पुनः प्रार्थितवान् इन्द्रं प्रति। तत्समये इन्द्रः तं प्रति पृच्छति, भोः भवताम् अभिप्रायः कः? किमर्थमेवं वेदाध्ययनार्थम् अधिकम् आयुः इच्छति भवान् इति इन्द्रः पृच्छति। तर्हि एषः वदति, अहं वेदाध्ययनं सम्पूर्णतया समाप्यैव अग्रे गन्तुम् इच्छामि। अत एव मया यावता एतत् न समाप्यते तावत्पर्यन्तं नूतनं शतायुः मया प्रार्थ्यते इति सः अवदत्। तर्हि इन्द्रः वदति, एतत् एवं त्वया साधयितुं न शक्यते। यावन्तोपि आयुंषि दीयन्ते मया तावद्भिः सर्वैरपि केनापि सम्पूर्णस्य वेदस्य गुरुमुखोच्चारण अनुच्चारणरूपेण अध्ययनक्रमेण न ज्ञातुं न समापयितुं शक्यते। अतः एषः निश्चयः त्यज्यताम्। अहं भवते काञ्चित् विद्याम् उपदेक्ष्यामि, यतः भवतां सर्वस्य अनन्तस्य वेदस्य ज्ञानं भविष्यति। अपि तु प्रत्येक अक्षरस्य उच्चारण अनुच्चारणरूपेण ग्रहीतुं न शक्यते इति कृत्वा सः तं तत्रैव स्थापितवान्। इतः परं भवान् अधिकम् आयुः मा पृच्छतु, अपि तु यदर्थं भवान् पृच्छति तत् प्रयोजनम् अहं कल्पयामि भवते इत्युक्त्वा काञ्चित् विद्यां, सावित्रविद्या इति भवति, ताम् उपदिशति। तदनन्तरं सः सर्ववेदज्ञानसम्पन्नः समभवत् इति श्रुतिरेव एकाम् आख्यायिकां वक्ति। तत्र एतद्वाक्यम् आगच्छति, अनन्ता वै वेदाः इति। भरद्वाजोः त्रिभिरायुर्भिर्ब्रह्मचर्यमुवास तगुम्ह जीर्णिं स्थविरं शयानं। 103 वर्षानन्तरं सः बहु वृद्धः सञ्जातः। तस्मात् तेन स्थातुं वा उपवेष्टुं वापि न शक्यमभवत्। सः शयान एव वेदाध्ययनं कृतवान् इति श्रुतिर्वदति। जीर्णः, स्थविरः, शयानः अपि तु वेदमेव अधीते। इन्द्रः उपव्रज्य उवाच, हे भरद्वाज, यत् ते चतुर्थम् आयुः दद्यां किमेनेन कुर्याः इति। तर्हि सः वदति, ब्रह्मचर्यमेवैनेन चरेयम् इत्युवाच। तर्हि इन्द्रः तस्मै पूर्वम् अदृष्टान् पर्वतत्रयं तस्मै दर्शयति।
तगुं गिरिरूपान् अविज्ञातानिव दर्शयाञ्चकार झटिति तस्य पुरतः त्रयः पर्वताः दृश्यन्ते। तर्हि सः तान् निर्दिश्य वदति, भरद्वाज वेदा वा एते अनन्ता वै वेदाः, एते सर्वे प्रत्येकः पर्वतः एकं वेदं व्यनक्ति द्योतयति। तेषु मध्ये भवता इयत्कालपर्यन्तम् एतद्वा एतैः त्रिभिः आयुर्भिः अन्ववोचथाः इति सः तेभ्यः गिरिभ्यः प्रत्येकस्मात् एकं मुष्टिपरिमितं मृदं गृह्णाति। तेषां हैकैकस्मान् मुष्टिना ददे। तर्हि तस्मै एतत् प्रदर्शयति, हे भरद्वाज एतद्वा एतैस्त्रिभिरायुर्भिरन्ववोचथाः, एभ्यः त्रिभ्यः गिरिभ्यः यावन्मया मुष्टिपरिमितं मृत् गृहीतं तावदेव त्वया इदानीं पर्यन्तम् आयुस्त्रये 300 वर्षे अधीतमस्ति। अथ इतरदननोक्तमेव यदवशिष्टं तत्सर्वं त्वया न अधीतम्। इदानीं चिन्तयतु भवान्, कति आयुः दत्तेपि भवता एतत् समापयितुं शक्यम्। अतः अनन्ताः वै वेदाः इति तेन उक्तम्। अतः वेदविषये एतद् अस्माभिः ज्ञातव्यम्। अनन्तपार ज्ञानराशिः शब्दराशिः वेदः इति। तत्र ऋक् यजुः साम इति त्रेधा विभागः भवति। तेषां लक्षणम् अग्रे प्रत्येकं वक्ष्यामः। ऋग्वेदविषये अपि ऋचां लक्षणं किम् इत्यादि अग्रे वक्ष्यते। पूर्वम् एतत् उपोद्घातसमये वेदानाम् आनन्त्यं ज्ञातव्यं, प्रयोजनं ज्ञातव्यम्। अनन्तरं तेषु मध्ये परिमिता वार्चः परिमितानि सामानि परिमितानि यजुगुंषि इत्युक्त्वा अथैतस्यैवान्तो नास्ति यद्ब्रह्म इत्यपि श्रुतिर्वदति। मन्त्राणां परिमितत्वम् अस्ति, तेषां विवरणात्मकानां ब्राह्मणानाम्, अनन्तरं तत्रत्य विषयविवरणरूपाणाम् अनुब्राह्मणानाम् आख्यायिकानां संवादादीनां प्रश्नोत्तराणाम् एवं बहुप्रकाराणाम् अन्त एव नास्ति। अतः वेदस्यापि ब्रह्म इति नाम भवति। ब्रह्म इत्युक्ते निरतिशय बृहत् इत्यर्थः। यतः अधिकतया किञ्चित् नास्ति तादृशं बृहत्तमम् इत्यर्थः ब्रह्मशब्दस्य। अतः वेदस्यापि वेदस्तत्त्वं तपो ब्रह्म इति अमरकोशेऽपि विद्यते। वेदशब्दस्य तत्त्वम् इत्यपि अर्थः भवति, तत्त्वं ज्ञापयति। ब्रह्मशब्दस्य तत्त्वम् इत्यपि अर्थः भवति, वेदः इत्यपि अर्थः भवति, तपः इत्यपि अर्थः भवति ब्रह्मशब्दे। वेदेपि तत्त्वज्ञानं भवति, तपोनुष्ठानं शक्यते कर्तुं, ब्रह्मप्राप्तिरपि भवति इति कृत्वा ब्रह्मशब्दः वेदेपि प्रयुज्यते, परब्रह्मण्यपि प्रयुज्यते, तपस्यपि प्रयुज्यते। ब्रह्मऋषयः ब्रह्मवित् इत्यादिषु तपस्विनोपि ब्रह्मशब्देन निर्दिश्यन्ते। तत्र वेदस्य अंशद्वयं ज्ञातव्यं। वेदलक्षणे एकः अंशः वेदाः नित्याः इति। वेदानाम् आरम्भः अन्तश्च नास्ति। अनादिनिधनाह्येषा वागुच्छिष्टा स्वयंभुवा इत्युच्यते। आदौ वेदमयी दिव्या यतः सर्वाः प्रसूतयः। वेदानां कदाचित् आरम्भः इति नास्ति, कदाचित् तेषां समाप्तिः इत्यपि नास्ति। अनन्तशब्दस्य द्वेधाप्यर्थः। शब्दराशेः अन्तः नास्ति, अन्तः इत्यस्य विनाशः इत्यपि एकः अर्थः अस्ति, सोऽपि नास्ति वेदविषये। अतः आदिनिधनरहितत्वम्, अनादिनिधनाह्येषा वाक् इति। अतः नित्यत्वं, सर्वदा वेदाः भवन्ति। वाचा विरूपनित्यया इति श्रुतिरेव वदति। नित्यया वाचा वयं त्वां स्तोत्रं कुर्मः इति। पूर्वे पूर्वेभ्यो वचेतदूचुः इति। यः कश्चित् पूर्वतनः सोऽपि तस्य आचार्यादेव गृहीतवान्, एवं सः सोऽपि स्वस्मात् इति पूर्वेभ्यः आचार्येभ्यः एव गृहीत्वा पूर्वेपि एतत् वेदवचः अस्मान् प्रति ऊचुः इति श्रुतिरेव भवति। अनन्तरं बहवः अंशाः मया तत्र उल्लिखिताः। एतत् सर्वम् अपेक्षितं वा न वा इति न ज्ञायते। मध्ये एतदस्माभिः ज्ञातुम् इष्टं। भवद्भिः किमपि प्रष्टव्यं चेत् यद्वा यदुक्तं मया तत् अवगम्यते वा, नो चेत् अन्यप्रकारेण किञ्चित् वक्तव्यं वा इत्यपि वदन्तु मध्ये, अनन्तरम् अग्रे गच्छामि।
Mahodaya, I have one question. Given a shloka in the Vedas, right? How can you identify if it is Rig, Sama, or Yajurveda based on? Is it the content that decides where it goes, or is it like how it is said? Like what determines where it goes, how it is classified? Yeah, this is a good question. Apito I am Sanskrit eva vadami. The ऋक् इत्यस्य पादबद्धत्वं विद्यते. यत्र अक्षराणां नियमः अस्ति यन्तः तर्हि अक्षराणां योगः अपेक्षितः. यथा प्रत्येकस्य पादस्य अष्टाक्षराणि भवन्ति, पादत्रयं भवति. एवमस्ति चेत् गायत्री इति एका छन्दः भवति. तत्र छन्दोबद्धं सर्वं पादयुक्तम् अक्षरनियमविशिष्टं यद्भवति तस्य ऋक् इति नाम. यथा भवत्या उक्तं श्लोकः इति, सामान्येन श्लोकरूपेण यद्भवति तत् ऋगेव भवति. यजुः इत्युक्ते तत्तु प्रश्लिष्टपठितं यजुः इत्युच्यते. पदानां संहितारूपेण उच्यते. तर्हि पादनियमः नास्ति. यथा इषयत्वोर्जेत्वा वायवस्थोपायवस्थ इत्युक्ते एतद् यजुः. अग्निमीळे पुरोहितं यजस्वे मृत्युजं होतारं धातुम् इत्युक्ते तत् ऋग् भवति. गानमस्ति चेत् तर्हि साम भवति. गानसमये अधिकतया स्वराणामपि योजनं भवति. यथा सामान्येन उदात्त अनुदात्त स्वरित प्रत्ययाः इत्युच्यते. सामवेदे अधिकतयापि सप्तस्वराः उपयुज्यन्ते. अतः श्रवणादपि ज्ञातुं शक्यं. श्लोकरूपेण छन्दोबद्धत्वम् अस्ति चेत् तेषां ऋक् यत्र अर्थवशेन पादव्यवस्था इति तस्य नियमः. मीमांसासूत्रे एवं तत् उद्दिष्टमस्ति. ऋक् इत्युक्ते अर्थवशेन पादव्यवस्था भवति, पादानां व्यवस्था भवति. गायत्री छन्दसि 3 पादाः, अनुष्टुप् छन्दसि 4 पादाः, पङ्क्ति छन्दसि 5 पादाः, शक्वरी छन्दसि 7 पादाः इत्यादि. अपि तु पादनियमः यत्र यत्र भवति अर्थवशेन पादव्यवस्था अस्ति चेत् तस्य ऋक् इति नाम. वेदमन्त्रः केनचित् किञ्चित् पठ्यते, श्रुत्वापि अस्माभिः एतत् ज्ञातुं शक्यं एषः ऋक् ऋचं वदति वा, यजुः वदति वा, साम वदति वा इति. साम्नि प्रायेण गानं साक्षात् ज्ञातुं शक्यं. साम्नि अपि विना गानं पारायणं क्रियते. तथापि स्वराणाम् आधिक्यात् सप्तस्वराणां सत्त्वात् तत् साम इति ज्ञातुं शक्यते. Yeah, this is based on the structure. The structure is dependent on whether it is metrical or it is prose or it is sung. So these are the 3 distinguishing marks. Rik is something which has specific metrical configuration. It can have number of quarters, padas, and pada is generally 1/4, but there are Gayatri Chandas has got only 3 pada, whereas Pankti has got 5. And there are also mantras which has Ekapada, Dvipada, etc. Only 1 pada, 2 padas. We will come to that. Anyway, in the Rigveda, when I am dealing with the Chandas or the Rishi or the Devata, or even Vinyoga, I will deal with this. Yeah, for the current question, yes, if somebody is reciting Vedas, then by the structure, we will be able to identify whether it is Rik, Yajus, or Sama. It can come in any Veda. Of course, Veda also has got a lot of Riks. Similarly, Samaveda also has got Yajus. Rigveda also has got some Yajus which are used in the Yajnas. So, all Vedas have all, but with that is predominantly composing or comprising in that Veda, that is the name given to that. So, Rigveda is predominantly comprised of Riks. Similarly, Yajurveda is predominantly comprised of Yajus. Samaveda is predominantly those which have singing as the major application. Does it answer your question? Yeah. गुरुवर्य भवता उक्तं वेदः इति आद्युदात्तः अपि च वेदः इति अन्तोदात्तः ते तयोः अर्थभेदः कः?
आमाम् अत्र अन्तोदात्तः उक्ते वेदशब्दः वेदाख्यशब्दराशिं यदा वदति तदा आद्युदात्तः आद्युदात्ते वेदः इत्येव वक्तव्यम् अनन्ता वै वेदाः इत्येव भवति तत् प्रायः अत्र मया एतदपि अत्र प्रदर्शितं दः इत्यस्य उपरि अत्र पश्यन्तु उपरि एका रेखा दृश्यते तत् स्वरितं ज्ञापयति तत्र संकेतः क्रियते विना संकेतं यः अक्षरः भवति स एव आचार्य भवतां पीपीटी अस्ति वा पीपीटी अस्ति चेत् न दृश्यते न यद् दृश्यते वा इदानीं स्क्रीन् दृश्यते किल न दृश्यते शेर् न कृतं प्रायेण आचार्य अधः कुत्र शेर् करणीयं स्क्रीन् अधः एकं शेर् स्क्रीन् इति भवति एकनिमेषं तत्र हरितवर्णस्य इत्युक्ते ज़ूम् स्क्रीन् कुत्र एकनिमेषम् अत्र पश्यामि ज़ूम् मध्ये रिकार्डिंग तो एक निमेषं पीपीटी शेयर करणीयं कुत्र शेयर अस्य स्क्रीन् कुत्र अस्ति यदा फुल स्क्रीन् क्रियते महोदय अधः पट्टिका भवति तत्र शेयर स्क्रीन् इति हरितवर्णस्य शेयर शेयर अस्ति भवतु तर्हि इदानीं दृश्यते वा आम् इदानीं दृश्यते तदेव भवतु यथा मया पूर्वं प्रायः प्रारम्भे 4-5 वा पङ्क्तयः पठिताः मया तस्य विवरणं मया दत्तमस्ति एतत्तु भवद्भिः उपयोक्तुं शक्यते भवन्तः तत्र डौन्लोड् कृत्वा उपयुञ्जन्तु अग्रेपि अत्र यद्यपि कक्षायां सम्पूर्णं न वक्तुं शक्यम् अनन्तरं पठित्वापि भवद्भिः प्रष्टुं शक्यते अपि तु एतत् सर्वं प्रमाणरूपेण एव विद्यते वेदवाक्यान्येव मया तत्र लिखितानि तस्य विवरणम् अपेक्षितं तदेव मया अत्र दीयते भवद्भिः किञ्चित् प्रष्टव्यमासीत् तदेव मम प्रश्नः अत्र पश्यन्तु वे इत्यत्र यदा मार्किङ्ग् न भवति तत् उदात्तम् इत्युच्यते उदात्तस्य सामान्येन स्वरस्य अङ्कनं न भवति किमपि अङ्कनं न भवति वे इति न अंकितं दः इति तु अंकितम् उपरि अंकितं चेत् स्वरितः इति नीचैः अंकितश्चेत् अनुदात्तः इति अत्र इस् इट् एडिटबल नौ कैन आई टाइप इट हियर भवतु अत्र पश्यामि संस्कृतेन मया योज्यते अत्र पश्यन्तु एषः अन्तोदात्तः वे इति नीचैः मया लिखितं तत् अनुदात्तं द्योतयति दः उदात्तः भवति वेदः अस्य अन्तोदात्तः इति वदामः तर्हि अस्य अर्थः दर्भमुष्टिः इति वेदेषु यज्ञेषु यत्र दर्भस्य प्रयोगः भवति एकमुष्टिपरिमितं दर्भं गृहीत्वा तत्र ऋत्विजः कार्यं कुर्वन्ति तस्य दर्भमुष्टौ वेदः अन्तोदात्तशब्दः प्रयुज्यते वेदः आद्युदात्तः ग्रन्थे प्रयुज्यते शब्दराशौ प्रयुज्यते अतः वेदः इत्येव अनन्ता वै वेदाः अत्र वे उदात्तः दास्वरितः भवति अनन्ता वै वेदाः इत्येव इन्द्रः भरद्वाजम् उक्तवान् तयोर्भेद वेदः इति दर्भमुष्टौ वेदः इति ऋगादिवेदेषु ऋग्यजुस्सामाथर्ववेदेषु प्रयुज्यते तदेव भेद अत एव स्वरेषु व्यत्ययः न करणीयः इति वेदे यदि स्वरः अन्यथा उक्तः तर्हि अन्यमर्थं बोधयिष्यति सः विरुद्धोऽपि स्यात् यदिष्टम् अस्माकं तस्य विरुद्धोऽपि भवितुमर्हति अतः तथा न स्यात् भवतु एषा पूर्वं मया योजिता आसीत् अनन्तरं मया निष्कासितं भवद्भिः पृष्टं भवतु तदपि तत्रैव भवतु चिन्ता नास्ति
धन्यवादः। पुनः पुनः दिवादिगणे विद् सत्तायाम् इति यद् धातु अस्ति तस्य तु विद्यते यद् वयं प्रयोगं कुर्मः तदेव वा? आमां विद्यते इत्येव। आमां तत्र एवं लिखितुं शक्यते। अत्र वेत्ति इति रूपं भवति विदज्ञाने इत्यस्य। वेत्ति वित्तः विदन्ति इति विदसत्तायाम् इत्यस्य विद्यते इत्येव। यथा भवद्भिः पृष्टं विद्यते इत्येव रूपं भवति। एवं विदुल्लाभे इत्यस्य विदन्ति विदन्ति इति वित्तः विन्दति इति अत्र विन्ते विन्दति सर अत्र विन्दति इति विदन्ति इति विन्दति विन्दते इति विन्दति इत्यपि भवति विन्दते इत्यपि भवति। एतद् उभयपदी अस्ति। विन्दते प्रजाम् इत्यादिकं विद विचारणे इत्यस्य विन्ते इति रूपं भवति। अत्र एषः अदादौ अस्ति। विदज्ञाने अदादौ भवति अदादिगणे अस्ति। विदसत्तायां दिवादौ अस्ति। विदुल्लाभे भ्वादौ भवति। विन्दति रुधादौ अस्ति। विचारणे इति रुधादौ भवति। एतदपि ज्ञातव्यं बहुषु गणेष्वपि वेदशब्दस्य निष्पत्तिः अपेक्षिता अस्माकम्। एकस्यैव पदस्य विभिन्न धातु विभिन्न गणेभ्यः धातुभ्यः एतत् प्रयुज्यते। न कोऽपि तादृशशब्दोऽस्ति संस्कृते वेदशब्दं विहाय अन्यस्य यस्य कस्यापि अनेक गणेभ्यः धातुः न प्रयुज्यते। तदपि एकं वैशिष्ट्यं वेदस्य कृते भवति। तदेव आधारत्वेन अस्ति इति कृत्वा वाणिनी एवं तत् योजितवान्। एतत् सर्वम् अपेक्षितम् इति। परन्तु यः कोऽपि धातुं वयं स्वीकुर्मः करणार्थेव सदा अर्थः आगच्छति वा? करणत्वं प्रायेण भवति। यतः वेदशब्दस्य साधनत्वं सर्वत्र इष्टम्। अलौकिक फलस्य पुरुषार्थस्य साधनार्थं यः उपायं वक्ति तदग्रे अहम् उक्तवान्। तत्र वेदेन करणात्मना धर्मः प्रमीयते। धर्मे प्रमीयमाणे तु वेदेन करणात्मना इति कर्तव्यताभागं मीमांसा पूरयिष्यति इत्युच्यते। वेदेन करणेन धर्मं कर्मत्वेन स्वीकृत्य धर्मं ज्ञातुम् इच्छामः। धर्मे जिज्ञासा अस्ति अस्माकं। धर्मं ज्ञातुं वेदः करणं भवति। अतः प्रायेण करणार्थत्वमेव। अन्यत्र कुत्रचित् अधिकरणार्थत्वमपि भवति। सत्तायाम् इत्यत्र अधिकरणार्थत्वमपि भवति। वेदे वयं परिनिष्ठिताः इति वक्तुं शक्यते। अपि तु प्रायेण तस्य प्रयोगः उपयोगः करणत्वेनैव साधनत्वेनैव। यत्किमपि पुरुषार्थं साधयति इति कृत्वा तत् साधनं तृतीयार्थः अत एव करणे प्रयुज्यते। पुनः एकः प्रश्नः। ऋग् यजुस्साम अथर्व इति चत्वारः वेदाः। तेषां तु ऋक् इति तत्र तु ऋच् स्तुतौ इति एव धातु किल? आमां ऋच स्तुतौ इति धातोः क्विप् प्रत्ययान्तः ऋक् इत्येव संजायते। स्तोत्रं क्रियते। येन स्तोत्रं क्रियते। स्तोत्र साधनम् इत्यर्थः। ऋचा स्तुवन्ति इत्यर्थः। ऋचा करणेन स्तुवन्ति देवान् देवादीन् इत्यादि। तत्रापि करणत्वम्। पुनः यजुः पूजा यज् पूजायां यज्देवपूजा संगतिकरणधानेषु इति धातोः यज्ञार्थं यत् प्रयुज्यते। यज्ञे यत् प्रयुज्यते तत्र विभिन्न संवादादिकं भवति। ऋतुभ्यः मध्ये अध्वर्युः होतारं वदति, उद्गातारं वदति, ब्रह्माणं वदति इत्यादिकं पृच्छति, वदति, संवदति। तत्र यज्ञे यद्यत् व्यवहारार्थं प्रयुज्यते यजुः इति भवति। तत्र प्रोस् रूपेण भवति। तत्र पद्यस्य अपेक्षा नास्ति। सामान्यव्यवहारे एतद् आहर जलमानय अनुमतिं ददातु, प्रायश्चित्तं करोतु, गानं करोतु, देवान् आह्वयतु इत्यादिकं वदति चेत् तर्हि संवादार्थं यद् भवति व्यवहारार्थं
तत्र छन्दसः अपेक्षा नास्ति, तदर्थमेव तत्र श्लोकरूपेण न भवति, अत एव यजुः इति संहितारूपेणैव भवति। पुनः सामश्च अथर्वश्च अपि कश्चित् धातु अधिकृत्य व्युत्पत्ति अस्ति वा? साम इत्येव एकः धातुरस्ति, साम सान्त्वप्रयोगे इति। शमनार्थं मनश्शान्त्यर्थं तृप्त्यर्थं ये आहूताः देवताः आगच्छन्ति यज्ञे तेषां मनः प्रमोदाय गानं क्रियते। गानेन किं भवति? साम साम नाम समत्वं, तेषां मनसि विरोधादिकं न भवति, क्रोधादिकं न भवति, बहु प्रीतिः प्रसादः भवति, अनुग्रहपराः भवन्ति। तर्हि साम सान्त्वप्रयोगे इति धातुः। एवं अथर्वधातोरपि हिंसा राहित्यम् इत्यर्थः। थर्व इति धातुरस्ति, हिंसार्थकः, हिंसा राहित्यं, हिंसायाः अभावः येन साध्यते। अस्माभिः पूर्वम् उक्तं शान्त्यर्थं वा पौष्टिकार्थं वा प्रयुज्यन्ते तत्र अथर्वणिकोक्तमन्त्राः प्रयोगे। हिंसा राहित्यार्थं यथा वयम् अनिष्टपरिहारं लब्धुं शक्नुमः तदर्थं यत् प्रयुज्यते तस्य अथर्वशब्दः। कः धातुः तत्र? थर्व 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 हिंसार्थकः धातुः। थर्वी इत्यपि अस्ति, थुर्वी थर्वी इत्यपि विद्यते। तत्र कश्चन अधिकः अक्षरयोजनं भवति, तत्तु इत् इत्युच्यते। तत्र केवलं प्रक्रियायां विशेषः भविष्यति। हिंसाराहित्यम् इष्टसिद्धिः अनिष्टनिवृत्तिः इत्यर्थे प्रयुज्यते। प्रायेण यत्र यज्ञः क्रियते तत्र राक्षसाः आगत्य तत्र विघ्नं कर्तुम् इच्छन्ति, तस्य शमनार्थम् एतद् अपेक्षितं। राक्षसाम् अपहत्यै भवति। यत्र कुत्रापि किञ्चित् सम्यक् कार्यं क्रियते तत्र विरोधोऽपि साक्षात् भविष्यति, अपि तु तस्य परिहारेणैव अस्माकम् इष्टं साधयितुं वयं शक्नुमः। वेदेषु परिहारार्थं प्रायश्चित्ताद्यर्थम् अथर्ववेदस्य प्रयोगः भवति। ब्रह्मा अथर्ववेदी स्याद् इत्युच्यते। सः ब्रह्मात्वो वदति जातविद्यां, यदा यदा कश्चन मन्त्रलोपः, द्रव्यलोपः, क्रियालोपः, नियमलोपः इत्यादि सञ्जायते तर्हि तस्य समाधानार्थं किञ्चित् अथर्व प्रयोगं सः वदेत्, ब्रह्मा वदेत्। तत्तु सञ्जायते, यत्र कुत्रापि किञ्चित् सम्यक् कार्यं भवति तर्हि ते सन्निहिताः भवन्ति, कुत्रापि लोपः भवतु इति ते अवधानेन पश्यन्ति, तर्हि कार्यं विघटयितुम् इच्छन्ति। तत्समये अथर्वणा तस्य समाधानं सञ्जायते। अत एव अथर्वशब्दः तत्र प्रयुज्यते। यावता ब्रह्मा कश्चिदस्ति अथर्ववेदी, तर्हि अस्य लोपः केनापि न साधयितुं शक्यम्, अस्माकम् इष्टसिद्धिः भविष्यत्येव इति तद् ज्ञापयति। धन्यवादः। भवतु, तत् अस्मिन् कक्षायां केवलम् अस्माभिः ऋग्वेदविषये वक्तव्यम्, अपि तु सामान्येन ज्ञानम् अपेक्षन्ते। अनन्तरमेव तयोर्मध्ये कथं ऋग्वेदस्य वैशिष्ट्यम् इति वयं ज्ञातुं शक्नुमः। भवतु महोदय, एकः वेदः स्वीकृतं चेत् सम्पूर्णतया एकमेव छन्दसि उपयुज्य all mantras will be in the same chandas? तथा नास्ति, विभिन्न छन्दांसि भवन्ति। छन्दसां प्रयोजनविषये छन्दोविषये वक्ष्यामि अग्रे। छन्दोविषये एकं तत्तत् सन्दर्भानुगुणं किञ्चित् भवति, द्वितीयं तत्र प्रतिपाद्यमानविषयानुगुणं भवति, तृतीयं तत्र तोष्यमाण देवतादि अनुगुणमपि किञ्चित् भवति। छन्दसां बहुप्रकारेण प्रयोगः अस्ति। कुत्र किं छन्दः प्रयुज्यते इति विषये तदपि वेदाङ्गत्वेन छन्दशास्त्रमित्यस्ति, छन्दसूत्राणि भवन्ति। तत्र विभिन्नप्रकारकाः प्राधान्येन 7 छन्दांसि भवन्ति। गायत्री, उष्णिकानिष्ठु, बृहति, पङ्क्ति, त्रिष्टुप्, जगति इति 7 छन्दांसि भवन्ति। तेषामपि अन्तर्विभागाः सन्ति। तत्सर्वम् अग्रे वयम् एतत् सर्वं तत्र कक्षायां पठामः। ऋषिविषये, छन्दोविषये, देवताविषये, विनियोगविषये अवश्यं पठामः। प्रत्येकस्य वेदमन्त्रस्य ऋषिच्छन्दो देवता विनियोग अनुबन्धचतुष्टयं भवति। अनुबन्धचतुष्टयविषये अपि वयम् अग्रे पश्यामः। अद्य केवलं वेदाः नाम किम्, अनन्तरं वेदानां प्रयोजनं किं, कुतः वेदाः, अनन्तरं कथं वेदस्य ज्ञानं सम्पादनम् इत्यादिकं तावदेव अद्य करोमि। अद्य च तत्र घण्टात्रयं तत्र तैः लिखितमस्ति सिलेबस् मध्ये। एतत्तु अरेञ्ज्मेण्ट् कृते, ऋग्वेदस्य अरेञ्ज्मेण्ट् विषये
यदि मन्त्राः अस्माभिः ज्ञाताः तर्हि मन्त्राणां तत्र योजनं कथं कृतमस्ति मण्डलरूपेण अष्टकरूपेण इत्यादिकं वयं पूर्वं पश्यामः। तदनन्तरं तत्र ऋषिविषये ऋग्वेदे कति ऋषयः के के किं किं दृष्टवन्तः एवं कति छन्दांसि किं प्रकारकाः कुत्र कुत्र एवं कियत्यः देवताः तत्र उक्ताः सन्ति तेषां विनियोगमपि योजयित्वा वक्ष्यामि। अतः अद्य केवलं यद् ज्ञातव्यं वेदो हि नाम कश्चन शब्दराशिः सः नित्यः सः अपौरुषेयः तदपि अग्रे वक्ष्यामि। एषः अद्य ज्ञातव्यः अंशः। वेदानां कश्चित् कर्ता नास्ति वेदाः अपौरुषेयाः इति एषः अन्यः तृतीयः अंशः अद्य ज्ञातव्यः। वेदो नाम कश्चन सनातनः शब्दराशिः सर्वार्थसाधकः इति पूर्वं तत् प्रथमांशं प्रथमपङ्क्तौ मया लिखितं। द्वितीयं तावत् तेषां नित्यत्वम् अनन्तत्वं तत् शब्दराशेः अन्त एव नास्ति नित्यत्वम् उक्तं मया वाचा विरूपनित्यया पूर्वे पूर्वेभ्यो वच एतदूचो अनादिनिधनः शेषा वागुत्सृष्टा स्वयंभुवा आदिर्नास्ति निधनं नास्ति इत्यादि। द्वितीय अंशः नित्यत्वं। तृतीयः अंशः अपौरुषेयत्वं तदिदानीम् अग्रे वक्ष्यामि। एतदंशत्रयं यदि मनसि भवति किन्नाम वेदः इत्यस्य उत्तरं दातुं वयं शक्नुमः। अनन्तरं कुतः वेदाध्ययनं करणीयं तर्हि वेदात् किं साध्यते इति प्रयोजनविषयक अग्रे भविष्यति। तृतीयं कथं वेदः ज्ञातव्यः गुरुपरम्परया अध्ययनं श्रवणपरम्परयैव अध्ययनं न लिखित्वा पठित्वा इत्यादिकम् अग्रे वक्ष्यते। अतः एतत् तृतीयम् अपेक्षितं तत्र किन्नाम वेदः कुतः वेदः अपेक्षितः कथं वेदः अध्येतव्यः इति विषये अद्य पश्यामः। अनन्तरं ऋग्वेदविषये ऋषिछन्दो देवता विनियोगविषये पृथक् वक्ष्यामि। अनन्तरं वेदेषु संहिता ब्राह्मण आरण्यक उपनिषत् विभागाः सन्ति। संहितायां किञ्चित् सूक्तं गृहीत्वा तस्य अर्थविवरणं करोमि। एवं ब्राह्मणे एवं आरण्यके उपनिषद्यपि। अतः सम्पूर्णं ऋग्वेदविषयम् अस्मिन् कार्यक्रमे अस्माभिः विव्रियते। अद्य कार्यम् एवमस्ति उपोद्घातरूपेण एव भवति। अतः सर्वैः एकरूपेण ज्ञानं स्यात् एतदेव सर्वैः अस्मिन्नेव अर्थे उच्यते इति कन्सिस्टेंट स्टैंडर्ड प्रॉपर अप्रोच स्पेसिफिक अप्रोच तदर्थम् अद्य इंट्रोडक्शन मया दीयते। अग्रे अस्य उपयोगः भविष्यति। अतः एतत् स्लैड् भवतां सविधे भवतु यदा कदापि पुनरागन्तुं शक्नुमः। Whenever there is a doubt you can come back, visit back and look at this. I have put them together. It's a compilation just to see it helps when you need. गुरुवर्य अत्र भवता उक्तं वाचा विरूप नित्यया इति मया न अवगतं। वाचा विरूप नित्यया इट मीन पद विश्लेषण मीन हाउ व्हाट इज द मीनिंग ऑफ द वर्ड एकस्य मन्त्रस्य एकः पादः एषः। तत्र कञ्चित् देवता वृषा इति भवति धर्मस्वरूपी तं प्रति वेदः वक्ति एकस्यां रुचि एतदागच्छति वृष्णे चोदस्व स्तुतिम् इति भवति। सुष्टुतिः नाम शोभना स्तुतिः तस्मिन् अस्मान् योजय इति श्रुतिः प्रार्थयति। तत् प्रार्थनसमये कीदृशवाचा वयं स्तोतुम् इच्छामः इत्यर्थे वेदवाचैव वयं स्तोतुम् इच्छामः न स्वकल्पितस्य लौकिकवाचा इति तां वाचं विशिनष्टि वाचः विशेषणम् एतत् नित्यया वाचा हे विरूप विरूप इत्येतत् सम्बोधनं धर्मदेवतायाः मन्त्रोक्तदेवतायाः विषये सम्बोधनं कृत्वा त्वाम् अहं नित्यया वाचा स्तोतुम् इच्छामि तादृशीं मतिं मेधां मह्यं प्रयच्छ देहि इति प्रार्थयति सः मन्त्रः। तत्र वाचा नित्यया इति केवलं नित्या वाग् अस्ति इति ज्ञापयितुं मया तत्र उद्धृतम्। एतत् तैत्तिरीय संहितायामपि आगच्छति ऋग्वेदेपि आगच्छति। अतः नित्या वाक् काचिदस्ति तया कश्चित् स्तोत्रं करोति तस्यैव सुष्टुतिः भवति शोभना स्तुतिः भवति। ततोऽपि अतिशयितं किञ्चित् नास्ति। तदर्थम् एतत् मया तत्र उद्धृतं। Just a part of a quotation. It's a fragment of a quotation. There is an eternal walk. That is the only point. Even the earliest people, the ancients knew from their teachers. Right? So there is no one who started. It doesn't have a beginning. So that Nitya has got beginningless, endless. So for those two,
वाक्य इंटरनल एविडेंस, दिस इज बेसिकली टू गिव एन इंटरनल एविडेंस भवतु। अनन्तरं तृतीयः अंशः अपेक्षितः अपौरुषेयत्वं नाम एकः अंशः अवधातव्यः। केनचित् पुरुषेण एकं वाक्यम् उच्यते, तस्य वाक्यस्य पौरुषेयं वाक्यम् इति वदामः। तर्हि वेदस्यापि उच्चारणं पुरुषैरेव क्रियते, नाम मनुष्यैः क्रियते। तर्हि पौरुषेयत्वम् अत्राप्यस्ति। मया वेदवाक्यं यदा उच्चार्यते तदापि पुरुषेणैव उच्चार्यते। तर्हि वेदे कः भेदः, कः विशेषः? लौकिकवाक्यं यथा काव्यं कश्चित् पठति, काव्यपठनसमये कालिदासस्य रघुवंशं कश्चित् पठति चेत् तस्य वाक्यस्य पौरुषेयत्वम् इति भवद्भिरुच्यते। स एव पुरुषः यदि अग्निमीळे पुरोहितम् इति वदति तर्हि अपौरुषेयम् इत्युच्यते चेत् किं नाम पौरुषेयत्वम् अपौरुषेयत्वं च इति विविच्य ज्ञातव्यं। तर्हि किं वदामः? पौरुषेयम् इत्युक्ते पुरुषेण उच्चारितम् इति न, पुरुषेण निर्मितम् इति। पुरुषेण निर्मितम् अहं किञ्चित् वक्तुम् इच्छन् किमपि शब्दं योजयामि। यथा पाणिनिः शिक्षायां वदति, यस्य कस्यापि प्राणिनः, प्राणिनां सामान्येन आत्मा इति शब्दः उपयुज्यते व्यवहारार्थम्। आत्मा नाम कश्चन चेतनः, ज्ञानवान् इत्यर्थः। कस्यचित् ज्ञानमस्ति, स्वविषयकं ज्ञानमस्ति, अन्यविषयकमपि ज्ञानमस्ति। तादृश ज्ञानस्य आश्रयभूतः आत्मा इति शब्देन उच्यते। पाणिनिः वदति, आत्मा बुद्ध्या समेत्य अर्थान् मनो युङ्क्ते विवक्षया। आत्मनः अनुभवः अस्ति, सुखदुःखादि अनुभवः अस्ति। आनन्दो वा भवतु, दुःखं वा भवतु, विरोधो वा क्रोधो वा भवतु, कामः वा भवतु, विभिन्नप्रकारेण भावाः भवन्ति, भावनाः भवन्ति। तेषां यदि सः वक्तुम् इच्छति, अन्येभ्यः एतत् विभक्तुम् इच्छति, तैः सह एतत् अनुभोक्तुम् इच्छति, तर्हि सः शब्दान् प्रयुङ्क्ते इति पाणिनिः शिक्षायां वदति। भाषा कुत्र उपयुक्ता इत्युक्ते कस्यचित् आत्मनः अनुभवः कश्चिदस्ति, तस्य अनुभवस्य अन्यैः साकं यदि तेन सम्भूय अनुभोक्तव्यं तर्हि शब्देनैव एतत् वक्तव्यं भवति, तत्र वाक् आगच्छति। तर्हि मम कश्चन अनुभवः अहं मम शब्देन अन्यं प्रति वदामि चेत् एतत् पौरुषेयम्। कस्य अनुभवः इति आधारेण इदानीं न कोऽपि वक्ता अस्ति, अपि तु शब्दः विद्यते। सृष्टिरपि नास्ति, इदानीं महाप्रलयः भवति इति चिन्तयन्तु। तत्समये गुरुवर्य, last 20 seconds there was some disturbance in your speech. Can you repeat what you said? The last 10 seconds. Fine. There was some internet connectivity issue, maybe it's possible. Yeah. यदा महाप्रलयः अस्ति इति चिन्तयामः, जगदेव नास्ति, जगतः सृष्टिर्नास्ति, प्रलयः सञ्जातः इति चिन्तयामः, तदापि वेदशब्दाः भवन्ति। वेदानां नित्यत्वम् इत्युक्ते अनादिनिधना यद्वा नित्या वाक् पूर्वेभ्यः पूर्वं वचः उक्तम् इत्युक्ते दिस् इस् टु बि नोटेड्। शब्दराशिः सर्वदा वर्तते, शब्दराशेः उच्चारणं कदाचित् भवति, कदाचित् न भवति। यथा एवं चिन्तयन्तु, कश्चन वेदस्य आचार्यः अस्ति, सः शिष्यान् वेदं पाठयति। यथा गुरुकुले आचार्यः अस्ति, शिष्यान् पाठयति। इदानीं यदा गुरुः स्वपिति, when he is asleep, सः वेदं जानाति वा न वा इति पृष्टे तस्मिन् वेदः विद्यते, तस्य उच्चारणं नास्ति इति वक्तव्यं भवति। एवमेव महाप्रलयेपि यद् भविष्यति शब्दराशिः, अपि तु तस्य प्रकाशनम् अभिव्यक्तिः नास्ति, तर्हि
नित्यत्वमस्ति, प्रयोगः नास्ति। प्रयोगकाले नूतनतया न क्रियते, यत् पूर्वं विद्यते तस्यैव प्रयोगः भवति इत्येकः अंशः। लोके तावत् मम कश्चन अनुभवः अहम् अन्यस्मै वदामि इत्युक्ते अहमेव कर्ता तत्र। किं पदं प्रयुञ्जीयां, कथम् एतत् विवृणुयां, यदा मया सामान्येन उच्यते सर्प्रैस्, अमेज्मेंट, वंडरमेंट, अस्टानिश्मेंट भवतु नाम कश्चित् आश्चर्यजनकं किञ्चित् अनुभूतं, केन पदेन सह वदेत्। बहूनां पदानां मध्ये किञ्चित् सः चिनोति। मम अनुभवस्य अनेन पदेन अहम् अन्यान् प्रति वदामि इति, तर्हि तत् पौरुषेयम् इति वदामि। भावः अनुभवः स्वस्मिन् वर्तते, तस्य अभिव्यक्त्यर्थं कश्चित् किञ्चित् पदं प्रयुङ्क्ते। यथा कालिदासः रघुवंशविषये किञ्चित् प्रयुक्तवान्। वाल्मीकिरपि योगेन दृष्ट्वा सर्वं यद्यत् सञ्जातम् अनन्तरं रामायणं लिखितवान्। व्यासोऽपि महाभारतं ग्रथितवान् इत्यादिकं पश्यामः। भगवद्गीतापि भगवता युद्धभूमौ अर्जुनं प्रत्युक्तम्। एतत् सर्वं पौरुषेयम् इति वदामः। तस्य सर्वदा अस्ति इति नास्ति, एवमेव स्यादिति नियमो नास्ति। अन्यच्च तस्मात् प्रयोजनं परिमितम् अस्ति। एतदपेक्षया यदि वेदविषये पश्यामः, यथा मोक्षार्थं कश्चित् किञ्चित् वक्तुम् इच्छति, तर्हि येन केनापि मोक्षः न लभ्यते। तदर्थं कश्चन विशिष्ट एव प्रयोगः कार्यः, तदस्माभिः ज्ञातुं न शक्यते। वेदात् पुरुषार्थ चतुष्टय लाभः अस्ति इति यदा विदुलाभे इति वयं वदामः। अविशेषेण सर्वपुरुषार्थाणां लाभः यस्मात् भवति सः वेदः इति। स तु अपौरुषे एव भवितुमर्हति। कस्यचित् संसारबन्धः, संसारान्मुक्तिः, एतदुभयमपि पुरुषार्थे अन्तर्भवति। तस्य कृते पौरुषेयेण वाक्येन न किमपि साध्यं साधयितुं वेदेनैव साध्यते। अतः शब्दराशिः यः सर्वदा अस्ति, यः न केनापि निर्मितः, सर्वदा विद्यते, अपि तर्हि तस्य ज्ञानं कथं भवति? तत्रैव ऋषयः इति केचन भवन्ति। तेषां किञ्चित् तपसा साधिता शक्तिः अस्ति, ग्रहीतुं शक्यं। सर्वदा सर्वत्र विद्यमानं शब्दं ते गृह्णन्ति। They receive the sounds already available in the ether, in the space. तादृशी शक्तिः येषाम् अस्ति, तत् कथम् आगच्छति तत्तु वेदेनैव उक्तमस्ति। तर्हि received or revealed would be the right word. एतत्तु पौरुषेयं न भवति, यद्यपि पुरुषेण उक्तं। पुरुषेण उभयमपि वक्तुं शक्यते। यथा अहं यदि वागर्थ प्रतिपत्तये अहं वाचं देवीं स्तौमि इति वदामि चेत्, वागर्थाविव सम्पृक्तौ इति कञ्चित् श्लोकम् अहं वदामि, अपि तु वागर्थाविव सम्पृक्तौ इति कालिदासेन प्रथमतया उक्तम् इति वयं जानीमः। वागर्थाविव सम्पृक्तौ इति मया यदा उच्यते, तत्तु अन्योक्तं मया उच्यते। मयापि किञ्चित् स्वतन्त्रतया ग्रन्थः ग्रथितुं शक्यते। एतदुभयमपि व्यतिरिच्य सर्वदा यदस्ति, यः कश्चित् वदति। यथा गायत्री मन्त्रः अस्ति इति गृह्णीमः। गायत्री मन्त्रस्य द्रष्टा विश्वामित्रः, तेन प्रथमतया सः मन्त्रः दृष्टः, अन्येभ्यः उपदिष्टः। अस्माभिरपि वक्तुं शक्यते, विश्वामित्रेणाप्युच्यते, अपि तु महदन्तरं विद्यते। विश्वामित्रेण यदा उच्यते, अस्माभिर्यदा उच्यते, तत्र महान् भेदः विद्यते। सः साक्षात् अनुभूतवान् मन्त्रं, मन्त्रार्थं, मन्त्रप्रतिपाद्यं, मन्त्रस्य शक्तिं, तस्य प्रयोगं, तस्य उपसंहारादिकं सर्वं ब्रह्मास्त्रपर्यन्तं तस्य प्रयोजनम् अस्ति। सः सर्वं ज्ञात्वा अनुभूय उपदिष्टवान्। केवलं शब्दः अस्माभिः अत्र अद्य उच्यते, तत्र तेनापि न कृतम्, अस्माभिरपि न क्रियते। अपौरुषेयं प्रयोक्तुं शक्नुमः,
प्रयोगेपि भेदः भवितुमर्हति शक्त्यनुसारं तपसः अनुसारम् अनुष्ठानानुसारम् नियमानुसारम् इत्यस्ति शब्दे महान् शक्तिरस्ति शब्दशक्तेः सीमा भवति वेदशब्दाः ततः उपरि किञ्चित् नास्ति यस्मात् परं नापरमस्ति किञ्चित् इति श्रुतिरेव वक्ति यस्मात् परम् अपरं न किञ्चिदप्यस्ति तदेव अपौरुषेय शब्दः इन्द्रोऽपि तत्र वृत्तान्तः मया उक्तः भरद्वाजः इन्द्रसंवादे इन्द्रोऽपि तं प्रति गिरिं प्रदर्शयति त्रीन् गिरीन् प्रदर्शयति स्वयमपि सम्पूर्णतया न जानाति प्रत्येकम् अक्षरं गुरुमुखात् श्रुत्वा यदस्ति अनन्तमस्ति इति जानाति अनन्तम् इत्युपदिशति अनन्तं सर्वं वक्तुं न कोऽपि प्रभवति अतः सर्वदा विद्यमानं न केनापि निर्मितम् अतः अपौरुषेयम् पुरुषाधीन रचना नास्ति पुरुषाधीन रचनत्वं नास्ति composition is not dependent on an individual so authorless in some sense we can call it as authorless तर्हि अभिव्यक्त्यर्थं कश्चन इष्ट एव केनचित् अभिव्यज्यते कश्चित् वदति उच्चारयिता अस्ति प्रयोक्ता अस्ति अपि तु कर्ता नास्ति वेदे कर्ता नास्ति वेदस्य आदिरपि नास्ति अन्तोऽपि नास्ति किं भविष्यति यद्यपि अद्यत्वे प्रायः 100 धर्माः सन्ति विभिन्न धर्माः सन्ति इति तैस्तैः अभिमानेन उच्यते अपि तु एक एव तादृशो भवति यः अपौरुषेयः तर्हि सर्वस्यापि मूलम् एतद् भवितुम् अर्हति यत्र परिवर्तनं न शक्यते कर्तुं मम एवम् इष्टम् इति मया तस्य परिवर्तनं न कर्तुं शक्यते तदर्थमेव कर्णपरम्परया श्रुतिपरम्परयैव एतद् ज्ञातं प्रप्रथमतया येन केनापि दृष्टं सः कञ्चित् प्रति उपदिष्टवान् कर्णाभ्यां श्रुत्वा सः अन्यं प्रति वाचा वदति सोऽपि कर्णाभ्यां श्रुत्वा वाचा वदति तदेव पूर्वे पूर्वेभ्यो वच एतदूचुः इत्युच्यते अग्रेपि मया बहवः तत्र वेदवाक्यानि तत्र उपयुक्तानि तत्र एतदप्यस्ति इति शुश्रुमपूर्वेषां येन तद्व्याचचक्षिरे इत्यादिकम् अस्ति इति शुश्रुमपूर्वेषां वयं श्रुतवन्तः इत्येव एवं तत्र बहवः अंशाः अग्रे भवन्ति अंशत्रयं पूर्वं जानन्तु नाम अनन्तरं तत् सर्वेषाम् अत्र पृथक् पृथक् विवरितुं न शक्यते प्रत्येकः पठतु अनन्तरं पृच्छतु नाम एतत्तु संवादरूपेण अस्माभिः कर्तुं शक्यते अस्ति इति ज्ञानार्थं बहुत्र प्रमाणानि सन्ति इति ज्ञानार्थमेव मया तत्र एतत् सर्वम् एकत्रीकृतमस्ति एवमपि भवतु अत्र कुतः इत्यर्थे सर्वपुरुषार्थसाधनार्थम् इत्युक्तम् अस्माभिः तदपि तत्र एकस्मिन् श्लोके एतदुक्तं पश्यामः अत्र पश्यन्तु इष्टप्राप्ति अनिष्टनिवृत्त्योः अलौकिक उपायबोधकः वेदः इति यथा इष्टप्राप्त्यर्थम् अनिष्टनिवृत्त्यर्थं च लौकिक उपायं वेदः न बोधयति यथा कस्यचित् क्षुत् अस्ति सः भोजनेन क्षुत् शाम्यति एतत्तु वेदः न वदति प्रत्यक्षेण ज्ञातं प्रत्यक्षेण परिहार्यं वेदेन नोच्यते एतत् लौकिकः उपायः अशनया पिपासा इत्याद्यर्थं वा भवतु यद्वा गृहादिनिर्माणं भवतु क्षेत्रे सस्यादिवर्धनं भवतु एतत् सर्वं वेदे नोच्यते प्रत्यक्षेण ज्ञातुं शक्यते अनुमानेन ज्ञातुं शक्यते साधयितुं शक्यते यत्र अन्यप्रमाणेन प्राप्तिरस्ति तत्र वेदः नागच्छति यत्र अन्यप्रमाणेन न किमपि ज्ञातुं शक्यं वेद एव प्रमाणं भवति तत्रैव वेदस्य प्रामाण्यं भवति तत्र इष्टप्राप्ति इष्टविषये एवं चिन्तयामः मनसः शान्तिः सर्वेषाम् इष्टा अपि तु शान्तिप्राप्तिः कथं तत्तु प्रत्यक्षेण न शक्यते साधयितुम् अनुमानेनापि न शक्यते साधयितुं वेदेषु सर्वत्र ओम शांति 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 इत्येव समापनं भवति वेदस्य परमं प्रयोजनं शान्तिलाभ एव
तत्र एकं प्रमाणमस्ति स एव सर्वशास्त्रज्ञः यस्य शान्तं मनः सदा कस्यचित् मनः सदा शान्तमस्ति चेत् सः सर्वशास्त्रज्ञः सर्वशास्त्राणां प्रयोजनं तेन लब्धम् इत्यर्थः तर्हि शास्त्राणि सर्वाणि मनःशान्त्यर्थं सन्ति तर्हि क्लेशः भवति मनः नाम किं मनः अस्ति वा न वा मनसः नियन्त्रणं कथं शक्यते एतत्तु प्रत्यक्षेण न ज्ञातुं शक्यते तादृशविषये श्रुतिः अस्मान् बोधयति इष्टप्राप्तौ इष्टम् अस्मदधीनं न भवति चेत् पराधीनं चेत् तर्हि श्रुतिः उपकाराय भवति अनिष्टनिवृत्तिरपि यथा व्याध्यादिकं सर्वान् बाधते शारीरिकव्याधिरस्ति मानसव्याधिरस्ति एतत् सर्वं बाधते अस्मान् तो तस्य निवृत्तिः एकं स्वास्थ्यं स्वास्थ्यस्य कृते औषधादिकं शक्यम् अपि तु निवारणं शक्यते वा व्याधिरेव न स्यात् तर्हि वेदोक्त एव उपायः अपेक्षितः भवति एवं रूपेण इष्टप्राप्तिर्वा अनिष्टनिवृत्तिर्वा यत्र लौकिकः उपायः नास्ति अलौकिक उपायबोधकः एव वेदः लौकिक उपायं श्रुतिर्न वक्ति यद्यपि श्रुतिष्वपि तत्र तत्र ऐहिकविषयाः उच्यन्ते अपि तु तत्र कश्चन आध्यात्मिकविषयः अधिकतया विवक्षितः यत्र श्रुतौ अस्ति अग्निः हिमस्य भेषजम् इत्येकं वाक्यमस्ति हिमस्य अग्निः भेषजम् अत्र पश्यामः यथा डिसेम्बर् मासे कुत्रचित् हरियाणा मध्ये वा हिमालय समीपे कश्चन यानेन गच्छति ट्रक् रूपेण गच्छति तेषां शैत्यबाधात् किं कुर्वन्ति वीथे मार्गस्य पार्श्वे अग्निं स्थापयन्ति तत्र गत्वा तत्र शरीरस्य औष्ण्यं सम्पादयन्ति अग्निः हिमस्य भेषजम् इति पामरस्यापि ज्ञातमस्ति कुतः श्रुतिः वदेत् श्रुतिर्वदति अग्निर्हिमस्य भेषजम् इति वदति अपि तु श्रुतव्यदुच्यते तत् एतदर्थं न शैत्यबाधार्थं भवान् किञ्चित् अग्निं योजयतु इति न वदति श्रुतिः अपि तु अग्नेः कश्चन शक्तिः केनचित् दत्ता विद्यते सा शक्तिः लोकानां कृते अपि उपयुज्यते कुतः अग्निरेव इति पृष्टे सा किं वक्ष्यति एतदपि न जानाति भवान् शैत्यस्य कृते अग्निरेव अपेक्षितम् इति सामान्यः वदति शैत्यं कस्मात् जायते तस्य कारणं किम् अत्र पश्यन्तु श्रुतौ वदति आकाशात् वायुः वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी इति श्रुतिः वदति अग्नेः जाताः आपः अद्भ्य एव शैत्यं सञ्जायते शैत्यम् अपां गुणमस्ति शैत्यस्य निवारणं यद्यपेक्षितं तस्य कारणं प्रति गन्तव्यं तस्य कारणम् अग्निरस्ति अतः शैत्यस्य बाधा यद् भवति तस्य निवारणार्थम् औष्ण्यम् अपेक्षितम् उष्णत्वं शीतत्वं लोके अनुभूयते तत् कस्य कथम् आयातम् इति वेदेनैव ज्ञायते पंचभूतेषु मध्येपि कस्य भूतस्य का शक्तिः कस्य कस्मात् सम्भवः तत् क्रमः कः सृष्टिक्रमः कः प्रलयक्रमः कः इत्यादिकं वेदेन उच्यते प्रयोजनं सामान्येन अस्माभिरपि दृश्यते यथा सूर्यः अस्ति वा न वा इति न कोऽपि सन्देग्धि न कस्यापि सन्देहो अस्ति सूर्यः अस्ति वा न वा आत्मा अस्ति वा न वा इति सर्वे विवृण् वेदः अस्ति वा न वा इत्यपि पृच्छन्तु जनाः सूर्यः अस्ति वा न वा इति न कोऽपि पृच्छति अपि तु श्रुतिर्वदति सूर्यमण्डले त्रयोपि वेदाः सन्ति ऋग्वेदो विद्यते यजुर्वेदो विद्यते सामवेदो विद्यते इति श्रुतिर्वदति तत्तु अस्माकं न दृश्यते सूर्यमण्डलं दृश्यते सूर्यप्रभा दृश्यते अपि तु सूर्ये किमस्ति इति न जानीमः सूर्यः कथम् उद्भूतः इति न जानीमः तर्हि श्रुतिर्वदति सूर्यमण्डलः मण्डलमस्ति सूर्यमण्डलं मण्डलाकारं सर्क्युलर् शेप् तत्तु ऋग्वेदः भवति तत्र ज्योतिरस्ति प्रकाशः विद्यते सः सामवेदः भवति तस्य मध्ये कश्चन पुरुषः अस्ति ध्येयः सदा सवितुर्मण्डल मध्यवर्ती नारायणः सरसिजासनसन्निविष्टः सः पुरुषः यजुर्वेदेन स्तूयते अतः मण्डलं ऋग्वेदः तत्र ज्योतिः सामवेदः तत्र मध्ये यस्तिष्ठति पुरुषः सः यजुर्वेदः
एवं सैषा त्रय्येव विद्या तपति श्रुतिः वदति सूर्यमण्डले त्रयी विद्या तपति त्रयी विद्या अस्माकं न दृश्यते सूर्यप्रकाशः दृश्यते अग्निर्हिमस्य भेषजम् इत्युक्ते यद्यपि लौकिकोऽयं विषयः अनुभवस्तरे तत्त्वस्तरे कथमेतत् सञ्जातम् इति पृष्टे वेदेनैव ज्ञातव्यं भवति अतः वेदे यदुच्यते तत्तु सर्वपुरुषार्थसाधकं तत्तु यत्किमपि इष्टं भवतु तस्य प्राप्त्यर्थं यत्किमपि अनिष्टं भवतु तस्य निवृत्त्यर्थं लौकिकं विहाय यदि अलौकिकः उपायः अस्ति तं यः बोधयति सः वेदः वेदभाष्ये सायणाचार्यैः यद् प्रारम्भे उक्तमस्ति तस्यैव मीमांसकैः एवम् उच्यते प्रत्यक्षेण अनुमित्या वा यस्तु उपायः न बुध्यते एनं विदन्ति वेदेन तस्मात् वेदस्य वेदता वेदस्य वेदत्वं किम् इति पृष्टे प्रत्यक्षेण वा अनुमानेन वा यः उपायः न ज्ञातुं शक्यः तादृशम् उपायम् अनेनैव जानन्ति यस्मात् जानन्ति सः वेदः वेदेन एनं विदन्ति कं विदन्ति उपायं विदन्ति यस्तु उपायः प्रत्यक्षेण अनुमित्या वा न बुध्यते तादृशम् उपायम् अनेन वेदेन विदन्ति तस्मात् वेदस्य वेदता तर्हि तस्य अन्योपि शब्दः प्रयोक्तुं शक्यते तत्र एतत् मीमांसासूत्रे विद्यते अनधिगतार्थगन्त्रे शास्त्रम् इति वेदस्य शास्त्रम् इति न वेदात् परं शास्त्रं वेदात् शास्त्रं परं नास्ति वेदादुपरि शास्त्रं नास्ति शास्त्रस्य एकं लक्षणम् अनधिगतार्थगन्त्रे अन्येन अनधिगतम् अन्यप्रकारेण न ज्ञातं तद् यत् ज्ञापयति तदेव शास्त्रम् अन्यप्रकारेण ज्ञातुं शक्यं चेत् वेदेन प्रयोजनं नास्ति यद् अन्यप्रकारेण न ज्ञातुं शक्यं तदेव ज्ञापयति तर्हि तस्य शास्त्रत्वं प्रमाणत्वं भवितुमर्हति अतः इष्टप्राप्ति अनिष्टनिवृत्त्योः अलौकिकम् उपायं यः बोधयति सः वेदः इत्युक्ते आत्मविषये इदानीं आत्मा इत्यस्ति इति कथं वयं जानीमः आत्मा अस्ति वा न वा कथम् अस्ति कुत्र अस्ति किं करोति कथं सुखदुःखादिकम् अनुभवति तत्तु वेदेनैव ज्ञातव्यं भवति एवं यत् अस्य प्रत्यक्षेण न कर्तुं न कोऽपि उपायः विद्यते एष एव आत्मा इति कश्चित् प्रदर्शयितुं न शक्नोति आत्मा अवश्यं स्यात् इत्यपि ऊहितुं न शक्यते यथा पर्वतः अस्ति तत्र आत्मा नास्ति चेर् टेबल् इत्यादिकं विद्यते तत्र आत्मा नास्ति सर्वत्र दृश्यमाने आत्मा स्यात् इत्यपि नियमो नास्ति यत्र आत्मा अस्ति यत्र नास्ति कथं जानीमः आत्मा चेत् कथम् अस्ति कथं नास्ति इति कथं ज्ञातुं शक्यं सः जन्मान्तरं लभते इति वेदेभ्यः ज्ञायते अस्माकं जन्मान्तरम् अस्ति वा न वा इति कथं वयं जानीमः एतत् सर्वं वेदादेव ज्ञायते अतएव अन्यप्रमाणैः अज्ञातं विषयं यः बोधयति सः वेदः तर्हि तस्य पौरुषेयत्वं न युज्यते केनापि पुरुषेण एतद् वक्तुं न शक्यते अत एव अपौरुषे अत एव नित्यः अत एव अनन्तः इति एतत् सर्वं वेदस्य स्वरूपविषये अस्माभिः ज्ञातं कुतः वेदः वै वेदास् इति कश्चित् पृच्छति चेत् एतदर्थमेव वै नाट् वेदास् हौ विल् यु डू वितौट् वेदास् एवं रूपेण शास्त्रे तत्र विचारः कृतः विद्यते तर्हि यदि वेदो नास्ति इति चिन्तयामः किं भविष्यति इत्युक्ते इदम् अन्धं तमः कृत्स्नं जायेत भुवनत्रयं यदि शब्दाह्वयं ज्योतिः आसंसारं न दीप्यते एतत् उदयनाचार्यैः उक्तमस्ति न्यायकुसुमाञ्जलौ ते वदन्ति यदि वेदो नाम ज्योतिः नासीत् तर्हि इदं भुवनत्रयमपि अन्धं तम एव अभविष्यत् इदम् अन्धं तमः कृत्स्नं जायेत भुवनत्रयं यदि शब्दाह्वयं ज्योतिः आसंसारं न दीप्यते यदि शब्दाह्वयं ज्योतिः वेदस्य शब्दः इत्यपि नाम विद्यते शब्दप्रमाणम् इति वदामः प्रत्यक्ष अनुमान शब्दाः प्रमाणानि इति वदामः शब्दः वेदं द्योतयति शब्दप्रमाणत्वेन वेदस्य प्राधान्यमस्ति प्रमाणेषु मध्ये शब्द एव उत्कृष्टः इत्युच्यते कुतः इत्युक्ते तत्र निहितविषयाणां गरिम्णा एवं भवति अतः अंशत्रितयं न केनापि कृतं सर्वदा भवति सर्वपुरुषार्थसाधकशब्दराशिः
एतत् वेदः किम् इत्यर्थे अस्माभिः ज्ञातव्यम्। अनन्तरं कुतः इत्युक्ते सर्वपुरुषार्थसाधकं तदेव हेतुः। कथम् इति विषये गुरुमुखेन एतत् अध्येतव्यम्। प्रायः 8 घण्टा सञ्जाता, तर्हि आगामिने कक्षायाम् एतद् वक्ष्यामि। अत्र विद्यते तत्, भवन्तः यदि समयः अस्ति शक्यते एकवारम् एतत् केवलं प्रथमं वाक्यम् अग्रे अहं विवृणोमि आगामिने कक्षायां। सत्सन्तानप्रसूत सदाचारनिष्ठ आत्मगुणोपेत वेदविद आचार्य उपनीतस्य व्रतनियमविशेषयुक्तस्य गुरुमुख उच्चारण अनुच्चारण पूर्वकम् अक्षरराशि ग्रहण फलम् अध्ययनम्। वेदस्य अध्ययनम् इति शब्दः प्रयुज्यते, पठनम् इति नास्ति, श्रवणम् इति नास्ति। वेदस्य अध्ययनं, स्वाध्यायः अध्येतव्यः इति श्रुतिः वदति। अध्ययनं नाम किम् इति पृष्टे इयत् तस्य विवरणम् अस्ति। उपनयनादि संस्कारवतः उपनयनं केन कार्यम् इति विषये सत्सन्तान प्रसूत सदाचारनिष्ठ आत्मगुणोपेत वेदविदा आचार्येण उपनीतः कश्चित्, तस्य उपनीतस्य वटोः माणवकस्य व्रतनियम विशेषयुक्तस्य स्नान संध्या अग्निकार्यादि स्नानं संध्या जपो होम इत्यादिकं मनुना उक्तं तत्सर्वं यः करोति व्रतनियम विशेषयुक्तस्य शिष्यस्य गुरुमुख उच्चारण अनुच्चारण पूर्वकम् अक्षरराशिग्रहणं, प्रत्येकम् अक्षरं ग्रहीतव्यं। न कोऽप्यक्षरं स्वेनैव पठितव्यं वा श्रोतव्यं ज्ञातव्यं वा, एवम् अक्षरराशिग्रहणफलं यद्भवति तदेव अध्ययनम्। एतत् अग्रे विवृणुमः। गीतायामपि कृष्णेन उक्तं तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। भवतु अद्य अत्र स्थापयामि। अनन्तरम् आगामिनि कक्षायाम् एतत् अग्रे सारयामः। यत्किमपि परिवर्तनम् अपेक्षितं सूचयन्तु। You can please give a feedback, how we should go, whether this is the way, some other way you would like. We can have interaction, we can have maybe change the speed, reduce Sanskrit. Maybe. If you want, I can bring in English in between, but it defeats the purpose. Basic purpose is to keep listening, keep talking, keep using. Only then you will get mastery over that. And in a master's course, we should definitely have only the language is being studied. Goes. आचार्य एतस्य पीपीटी शेयर कुर्वन्ति चेत् सर्वे एकदा पठित्वा अपि आगन्तुम् अर्हन्ति। अहं मेल् करोमि तस्मै सुश्रुतस्य कृते, सः प्रायः शेर् करिष्यति भवतां कुत्रचित् निक्षिप्य भवतां कृते डौन्लोड् कर्तुं सः अरेञ्ज् करोति। अहं मेल् करोमि तस्मै। अस्तु आचार्य। And this will keep growing. Today I have made something, tomorrow I will add some more. That is okay. We will keep making this available. Of course, the recording also must be available later. Recording bhavati asti acharya. Yeah, you could also maybe use the play it again. Maybe that's another thing. That will have the explanation also. Anyway, I will share this file. That is not a big issue. In fact, this morning, 10 minutes before, I was just trying to put various things together. There are a number of things. I have maybe hundreds of such presentations and things. You can try to share. There's no issue. Different languages, different ways, even computer programs, a lot of things we have done. There is also a website of ours where the whole thing can be seen. Anyway, I'll deal with them as we go along. There's no problem. Website sanketa kim mode? Atra likhitamasti parankushan.cloudapp.net. In the slides, I have written that. I have just tried to see that, okay, you can get the entire Veda, all Vedas, the comment, all of them have put in one place. All Shastras. In fact, last course also I ran from our site only. Vedas, Vedangas, all of them. So about 30 years we have taken to build a big repository. This was done through Government of India and various things. So this is there. I will use them. I will use them. I'll also instruct how somebody can benefit out of that. But only in Sanskrit. There's nothing more, no other language. Yes. It's a repository. We have tried to build a good, authentic repository that exists. And these things can be searched. We can find where they are, etc. That is why I have not given the sources anywhere. You can just search in our site and get where they are. So that is not an issue, basically. Forbidden iti vadati mहोदय. Sorry? Forbidden iti agachati. No, there is a registration required. So you can just send a mail. Astu. You have to just, I'll just give a registration so that I don't open it for everybody. It is not a public site. We want it to be kept for only the
seekers. Okay, we just want to be Sadhakas, clear who is using it. Kind of. There are lots of misuse today. If you put something somewhere and selectively taking things, and then and a lot of distortions, and then willful misuse. Yeah, you can just send a mail. What I can do is, that's why if I get a list of the mail IDs of people, I can just send out. When you have to just ask for the registration thing, we'll give you a code. With that, you can log in. It will be there till the end of the course. There is no problem. You can use that. Yeah, that is another requirement, because I thought whenever you have free time, you can always go through the inquisitiveness and then come back. That is fine. So Fine.